ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे गतपाठः 45 पाठः प्रवृत्तः। अस्मिन् 45 पाठे अस्माभिः सर्वादौ तत्र अण्योरनार्षयोर्गुरूपोत्तमयोः ष्यङ्गोत्रे इति सूत्रस्थः अवशिष्टः विचारः कृतः। तत्र कौमुदगन्ध्या इत्यस्य रूपस्य सिद्धिः कृता। अत्र अणः स्थाने ष्यङादेशः विहितः। ततश्च इयन्तस्य उदाहरणं वाराह्या इति दृष्टं। तत्र इयः स्थाने नाम ष्यङादेशस्य उदाहरणम् इदं दृष्टं। तदनन्तरं प्रत्युदाहरणानि पठितानि। तत्र वासिष्ठी वैश्वामित्री इत्यादिषु प्रयोगेषु अपि अणः स्थाने ष्यङादेशः मा भूत् तदर्थं सूत्रे अनार्षयोः इति पदं पठितम्। औपगवी इत्यस्मिन् प्रयोगे अपि अणः स्थाने तत्र ष्यङादेशः मा भूत् तदर्थं गुरूपोत्तमयोः इति पदस्य सूत्रे प्रयोजनमस्ति। तत्र अहिच्छत्रे जाता आहिच्छत्री इत्यत्र जातार्थे यः अण् तस्य स्थाने ष्यङादेशः न भवतु तदर्थं सूत्रे गोत्रे इत्यस्य पदस्य चारितार्थ्यं वर्तते इति एतावन्तः विषयाः पठिताः। ततश्च विशेषः व्याख्यायाम् अयं पठितः यत् अस्मिन् सूत्रे तत्र साक्षात् नाम तत्र साक्षात् ष्यङ एव आदेशः तु कर्तुं न शक्यते। तेन औदमेय्यायाः अपत्यम् औदमेयेय इति न सिद्ध्यति। कुतः? यतः ष्यङः अपत्य प्रत्ययत्वाभावेन यलोपस्य तत्र प्रसक्तिरेव न भवति। सति तु आदौ अणि अथवा इ तत्र यलोपविधाने नास्ति काचिदपि समस्या। अतः नैव अत्र साक्षात् ष्यङादेश एव ष्यङ् प्रत्ययविधानमेव कर्तुं शक्यते, अपि तु तत्र अणयोः स्थाने एव ष्यङादेशः विधीयते इति एते विशेषाः पठिताः तत्र अस्मिन् सूत्रे। तदनन्तरम् अणयोः स्थाने ष्यङादेशविधायकं सूत्रान्तरं पठितं गोत्रावयवात् इति। तत्र गोत्रावयवशब्दस्य विशिष्टः अर्थः अस्माभिः दृष्टः। भाष्यप्रामाण्यं पुरस्कृत्य च गतसूत्रे गोत्रशब्दः यः पठितः तस्य च अत्र या अनुवृत्तिः भवति तत्र तु पारिभाषिकमेव गोत्रम् अपत्यं पौत्रप्रभृतिगोत्रमिति विवक्षितम् इत्यपि अस्माभिः विषयस्तत्र स्पष्टीकृतः। गोत्रावयवात् इति सूत्रं च अगुरूपोत्तमार्थम् अस्ति इति पठितम्। अपि च गोत्रात् अवयुतम् अर्थात् मिश्रितम् अनन्तरापत्यं तदर्थम् अपि एतत् सूत्रम् आरभ्यते इत्यपि तत्र अस्य सूत्रस्य आरम्भस्य प्रयोजनानन्तरं भाष्ये उक्तं वर्तते इत्यपि अस्माभिः सिद्धान्तः पठितः। पौणिक्या भौणिक्या इत्यादीनि उदाहरणानि च तत्र साधितानि इति एतावान् विषयः गते 45 पाठे अस्माभिः पठितः। तदधुना अस्य अपत्याधिकारप्रकरणस्य अग्रिमः पाठः 46 पाठः आरभ्यते।
मन्ये अयम् अन्तिमः पाठः अस्य अपत्याधिकारप्रकरणस्य भवतु। तदर्थं वयं तदेव श्यङः विधाने एव अग्रिमं सूत्रम् अधुना पठन्तः स्मः। श्यङः प्रकरणे एव तत्र अग्रिमं सूत्रं वर्तते, क्रौड्यादिभ्यश्च इति। तत्र सूत्रे द्वे पदे स्तः, क्रौड्यादिभ्यः इत्येकं। पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। ततः च इति अव्ययपदं भवति। तत्र उच्यते क्रौडिः आदिः येषां ते क्रौड्यादयः, नाम कश्चन गणः एषः। कः? क्रौड्यादिगणः। तेभ्यः क्रौड्यादिभ्यः इति प्रकृतसूत्रं प्रति तद्धिताः गोत्रे, नाम तदेव अणियोरनार्षयोर्ग्रूपोत्तमयोः श्यं गोत्रे इत्यतः गोत्रे, ततः एव श्यं, ततः एव स्त्रियाम् अणियोरनार्षयोर्ग्रूपोत्तमयोः श्यं गोत्रे इति खलु? नैव, ततः स्त्रियां न, स्त्रियाम् इति तु अधिकारः एव वर्तते, यश्च अस्माभिः स्त्रीप्रत्ययप्रकरणे अपि सङ्कीर्तितः पठितश्च। ज्ञाप्रातिपदिकात् इत्यतः प्रातिपदिकात् प्रत्ययः परश्च, एतत् सर्वमपि प्रकृते उपलभ्यते। समीचीनम्। तत्र अनुवृत्त्यादिकं सर्वं पठितं, सूत्रार्थः द्रष्टव्यः अस्ति। ततः पूर्वम् अत्र वयं क्रौड्यादिगणे पठितान् शब्दान् एकवारं पठामः। तत्र के शब्दाः इति चेत्, क्रौड्यादिगणे शब्दाः इत्थं भवन्ति: क्रौडी, लाडी, व्याडी, आपिशलि, आपक्षिति, चौटयत, चैपयत, वैटयत, सैकयत, बैल्वयत, सौधातकी। ततः सूत्रद्वयं वर्तते, गणसूत्रद्वयं, सूतयुवत्याम् इत्येकं, ततश्च भोजक्षत्रिये इति अपरं। ततः यौतकी, कौटी, भौरिकी, भौलिकी, शाल्मलि, शालास्थली, कापिष्ठली, कापिष्ठली न कापिष्ठली ईकारान्तम्, अन्तिमं गौरक्ष्या इति एते शब्दाः क्रौड्यादिगणे पठिताः वर्तन्ते। सम्यक्। तत्र किं कथयति व्याख्याता इति एकवारं पश्यामः। कथयति प्रत्ययविधिः इति भाष्योक्तं पक्षान्तरमाह श्यं प्रत्यय इति। कुतः इदम् उच्यमानं वर्तते? नाम एतावता श्यम् इति प्रत्ययत्वेन न पठितः अस्माभिः। गतसूत्राभ्यां द्वाभ्यां श्यम् इति आदेशत्वेन पठितः। अणः स्थाने इयः च स्थाने सः आदेशत्वेन पठितः। परन्तु अस्मिन् सूत्रे, अग्रिमे च सूत्रे अयं यः श्यम्, यश्च अस्माभिः अणियोरनार्षयोः इत्यस्मात् सूत्रात् अत्र गृहीतः, सः श्यम् अत्र आदेशो न प्रत्ययः इति भाष्ये उक्तं। कथयति इति भाष्योक्तं पक्षान्तरमाश्रित्याः श्यं प्रत्यय इति मूले पश्यन्तु। स्त्रियां श्यं प्रत्ययः स्यात्, नाम क्रौड्यादिगणे पठिताः ये शब्दाः तेभ्यः शब्देभ्यः स्त्रियां श्यं प्रत्ययो भवति इत्यर्थः। एवं खलु कथयति पूर्वेण सिद्धे, नाम श्यङः एव विधानं कर्तव्यं खलु, आदेशत्वेन वा कथञ्चित् वा
प्राक्तनेन सूत्रेण एव भवति खलु। कथयति किमर्थम् एतत् सूत्रं तर्हि कुतः आरब्धं तस्य समाधानमुच्यते इत्यतः आह। अतः कथयति, किं कथयति, अगुरूपोत्तमार्थः एवं खलु, आनणीयन्तार्थश्च इति इत्युक्तं। अगुरूपोत्तमार्थः आनणीयन्तार्थश्च अयम् आरम्भः। नाम क्रौड्यादिशब्दे तादृशाः शब्दाः वर्तन्ते बहवः, ये गुरूपोत्तमाः न वर्तन्ते। कदाचित् अणन्ताः स्युः ते, इयन्ताः अपि स्युः, क्रौडी लाडी व्याडी इत्यादयः, परन्तु अथवा आपिशलि इति वा, परन्तु तेषां गुरूपोत्तमत्वं नास्ति केषाञ्चन शब्दानां। केषाञ्चन तु वर्तेत अपि। अपि च किं कथयति, अणियन्तार्थः च अयमारम्भः इति। नाम बहवः अण्णन्ताः न वर्तन्ते, अनियन्ताः इयन्ताः अपि तत्र न वर्तन्ते। अतः ये गुरूपोत्तमाः न वर्तन्ते अस्मिन् गणे तेभ्यः अपि ष्यङ् प्रत्ययः भवतु। ये च अणन्ताः अथवा इयन्ताः न सन्ति तेभ्यः अपि ष्यङ् प्रत्ययः भवतु। एतदर्थम् इदं सूत्रम् आरब्धं वर्तते इत्यर्थः। विशेषस्तु उदाहरणसिद्धिवेलायां स्फुटी भविष्यति सूत्रकारस्य अभिप्रायः। नाम कुतः इदं सूत्रम् उक्तमेव, परन्तु यदुक्तं तस्य अनुभवं वयम् उदाहरणेषु करिष्यामः इत्यर्थः। उदाह्रियते किं, क्रौड्या कथं विग्रहं प्रस्तौति। क्रोडस्य अपत्यं स्त्री इति विग्रहे अत इञ इत्यनेन इञ इति प्रत्ययः। एवं खलु, क्रोड इञ आदिवृद्धिः, क्रौड इञ क्रौडी, एवं खलु। तर्हि तत्र उच्यते तत् क्रौडी इति सिद्धं खलु। क्रौडी इत्यस्मात् ष्यङ्, सम्यक्। क्रौडी इत्यस्मात् ष्यङ् न, परन्तु क्रौडी इत्यत्र विद्यते यः इञ तस्य स्थाने ष्यङ् इति प्रत्ययः एव। अतः क्रौड् या आ इत्येव खलु। नैव, अत्र इञः स्थाने नास्ति। इञः स्थाने चेत् तर्हि तु प्राक्तनेनैव न, प्राक्तनेन अपि न सिद्ध्यति, परन्तु ष्यङं कुर्मः। तर्हि क्रौडी या, ष्यङ् इति यकारादिः खलु प्रत्ययः, यकारादिः अस्ति इति कृत्वा तत्र भत्वात् इकारलोपः वक्तव्यः। अतः क्रौड् या क्रौड्य, ततः यश्चाप् इत्यनेन टाप्, क्रौड्या, अदन्तत्वात् टाप् न चाप् इति, अदन्तत्वात् चाप् खलु प्राप्तः भवति, अतः क्रौड्या इति रूपं सिद्धं भवति। पूर्वेण कुतः सिद्धिः न जायमाना अस्ति अत्र, तत् कथयति। इह त्र्यादीनाम् अन्त्यम् उपोत्तमम्, त्र्यादीनाम् अन्त्यम् उत्तमम्। अत्र उत्तममेव नास्ति भोः, यतः उत्तमवर्णः कस्मिन्, उत्तमसंज्ञकः क्व लभ्यते, यत्र शब्दे न्यूनातिन्यूनं तत्र त्र्यादयः अपेक्षिताः भवन्ति। नाम त्रयः वर्णाः अपेक्षिताः वर्तन्ते। यद्यपि क्रौड् इत्यस्मिन् शब्दे त्रयः वर्णाः सन्ति, परन्तु त्रयः स्वराः अपेक्षिताः भवन्ति इत्यस्ति विषयः। अतः त्र्यादीनाम् इत्यनेन त्रयः स्वराः ग्राह्याः। क्रौडी इत्यस्मिन् शब्दे तु स्वरद्वयमेव, औ अपि च इ। इतः पूर्वम् अस्माभिः अणियोरनार्षयोः इत्यत्र यानि उदाहरणानि साधितानि, तेषु उदाहरणेषु भवन्तः द्रष्टुं शक्नुवन्ति। किं नाम सर्वेषु उदाहरणेषु न्यूनातिन्यूनं स्वरत्रयं लक्ष्यते वा न वा। यथा कौमुदगन्धी
त्रिभ्यः अपि अधिकाः वर्तन्ते स्वराः। वराः त्रयः स्वराः वर्तन्ते। अतः तेन स्वराः ग्राह्याः इति विषयः अधुना अत्र आगत्य स्पष्टः भवति। न तु वर्णाः परन्तु स्वराः। अन्यथा क्रौडशब्दे किं वर्णाः त्रयादपि अधिकाः वर्तन्ते। क र औ ड अ इ क्रौडी इत्यस्मिन् शब्दे, परन्तु स्वराः एव तत्र ग्राह्याः इति सद्यः एतावता स्पष्टता जायते। अतः किं कथयति? आम्, नाम त्रयादीनाम् अन्त्यम् उत्तमम्। अत्र त्रयः स्वराः नास्ति इति कृत्वा अत्र अन्त्यस्य उत्तमसंज्ञा न भवति। तदेव कथयन् अस्ति। इत्युक्तेर्न गुरूपोत्तमत्वम्, अतः अस्य गुरूपोत्तमत्वं नास्ति इति भावः। कथयति? मनुष्यनामत्वे त्वण् इति अण् कस्मिन् विषये उच्यते? इयं पूर्वं विहितः अस्माभिः। क्रौड्या इति रूपं तु साधितम्। आं, प्रायः अग्रिम उदाहरणविषये कथयिष्यति। गोकक्ष्या इत्यस्य उदाहरणविषये कथयिष्यति। भवतु। नैव तस्मिन् उदाहरणे तु भिन्ना व्यवस्था अग्रे उच्यमाना वर्तते। व्याड्या इत्यत्र कथयन् अस्ति प्रायः मनुष्यनामत्वे अण्। क्रौड्या इति तु सिद्धं। चाप् आगच्छति, ततः तत्र रूपसिद्धिः तस्य भविष्यति। तर्हि मध्ये यदुक्तवान् किं? मनुष्यनामत्वे अण्, नाम अण् विहितः, परन्तु क्रौड्या इत्यत्र तु अस्माभिः अणेव न विहितः खलु। तस्य रूपसिद्धिः कथम् आरब्धा? क्रोडस्य अपत्यं स्त्री इति विग्रहे अत इय इत्यनेन इय। तर्हि अणविषयः इति कस्य कृते उक्तं वर्तते? नाम अण् इति, नाम एषा पङ्क्तिः या व्याख्यात्र उच्यमाना वर्तते, मनुष्यनामत्वे त्वण् इति उच्यमानं वर्तते। नाम तत्र मनुष्यनामत्वे तु अण् इति अस्य का विवक्षा इति द्रष्टव्यम्। यतः व्यडस्य गोत्रापत्यं, यदि द्वितीयमपि उदाहरणम् अत्र स्वीकुर्मः, क्रौड्या इति तु सिद्धं, परन्तु द्वितीयमपि उदाहरणमत्र यदि स्वीकुर्मः, किं व्याड्या, तर्हि तत्र व्यडस्य गोत्रापत्यम् इत्यस्मिन् अर्थे अत इय इत्यनेन इय इत्येव खलु प्राप्तं भवति। अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इति प्रसङ्गस्तु अत्र नास्ति। अतः एषा पङ्क्तिः तत्र चिन्त्या, नाम अस्याः सम्बन्धः कुत्र वर्तते? एवं खलु। अथवा नाम एतेनैव उदाहरणेन अस्ति वा इति। केन? क्रौडी इत्यत्र। नाम मनुष्यनामत्वं यदि स्वीकृतं तर्हि तु अण् भविष्यति। केन? एतेनैव। केन? अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इत्यनेन एव। तदा क्रौडिः इति न, क्रौडः इति सेत्स्यति इति कथयति। तथा चेत् अणः स्थाने, ततः चेत् अण्णन्तत्वात् प्रकृते क्रौड इत्यस्मात् एव तत्र श्यङ् भविष्यति। केन? क्रौड्यादिभ्यश्च। परन्तु अस्याः पङ्क्तेः स्वारस्यं तथापि परिस्फुटं न भवति। कुतः? यतः साक्षात् क्रौडीशब्दः एव गणे पठितः। भोः, कथम् अत्र अण्? अतः अण्णन्तस्य तु अत्र प्रसङ्गः एव नास्ति। अतः मनुष्यनामत्वे अण् इति यद् वदन्नस्ति व्याख्याता, तत् प्रायः तदेव। क्रोडशब्दात् मनुष्यनामत्वे गम्यमाने अत्र अण् प्रत्ययः भवति। अण्णन्तस्य श्यङ् एतेन विधीयेत, परन्तु अण्णन्तस्य श्यङ् तु भवितुमेव नार्हति। कुतः? यतः क्रौड इति शब्दः अण्णन्तः सेत्स्यति, स च अस्मिन् गणे नास्ति। अत्र तु क्रौडी इत्येव वर्तते। तर्हि व्याख्यातुः अभिप्रायः एवं ग्राह्यः। मनुष्यनामत्वं यदि ग्राह्यं तर्हि अवृद्धाभ्यो इत्यादिना अणि सति अण्णन्तत्वात् ङीवेव विधातव्यः। अतः क्रौडी इति लप्स्यते, क्रौड्या इति न लप्स्यते। यदि प्रसिद्धं कस्यचित् मनुष्यस्य नाम वर्तते तर्हि इति।
परन्तु तत्रापि अवृद्धाभ्यः इत्युक्तं खलु। आम् आं, क्रोडशब्दस्य वृद्धत्वं नास्ति, यतः आदिवर्णः वृद्धिसंज्ञकः नास्ति, ओकारः इति वर्तते। अतः तादृशी विवक्षा अत्र व्याख्यातुः स्यात् इति अहं भावयामि। भवतु नाम इदानीं द्वितीयम् उदाहरणं द्रष्टव्यं। व्याड्या व्यडस्य गोत्रापत्यम् इत्यस्मिन् अर्थे अत इञ इत्यनेन सूत्रेण इञ प्रत्ययः व्याडी इति सिद्ध्यति। सम्यक्। तर्हि तत्र स्त्रीत्वे विवक्षिते व्याडिशब्दः क्रौड्यादिगणे पठितः इति कृत्वा व्याडिशब्दात् श्यङ् इति प्रत्ययः, व्याडि य लोपः कस्य? इकारस्य, केन? यस्येति इत्यनेन। अतः व्याड् य व्याड्या यश्चापि इत्यनेन चापि सति व्याड्या इति रूपं सिद्ध्यति इत्यर्थः। सम्यक्। अस्मिन्नेव गणे तत्र अस्माभिः शब्दान्तरमपि दृष्टं खलु। तत्र अग्रे उदाह्रियमाणं वर्तते गोकक्ष्या। अत्र मम पादटिप्पणीकारः तत्र उदाहरति किं नाम नास्ति इति। नाम अयं शब्दः तत्र क्रौड्यादिगणे पठितः वा न वा? क्रौडिलाडि व्याडि अपीश्लि आपेक्षति चौटयत वैपत् इत्यादि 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 इत्यादि। गोकक्ष्य, गोरक्ष्य इति अस्ति खलु। गोरक्ष्य इति तु दृश्यते सर्वान्ते, परन्तु अत्र कः पाठः दृश्यते? गोकक्ष्य। अयं पाठः प्रायः बालमनोरमा व्याख्यानुसारी वर्तते। गणपाठः अस्माभिः दृष्टः, तत्र तु गोरक्ष्य इति दृश्यते, परन्तु गोकक्ष्य इति उदाहृतं वर्तते। अतः गणपाठे पाठभेदः एतेन अस्माभिः मन्तव्यः अत्र। सम्यक्। अतः प्रकृते अस्तु, बालमनोरमा व्याख्यानुरोधः पाठः एव अस्माभिः अत्र स्वीक्रियेत। किं कथयति व्याख्याता अग्रे? गोकक्ष्यशब्दः गर्गादिययन्तः, नाम गर्गादिगणे पठितः ञयन्तः, ञञ् प्रत्ययान्तः इत्यर्थः। कथयति तस्य अनणियन्तत्वेपि श्यङ्, नाम सः न तु अणन्तः वर्तते न च इञन्तः वर्तते, अतः साक्षात् तस्मात् अयन्तात् गोकक्ष्य इति शब्दात् तत्र श्यङ् प्रत्ययः विधीयते। तर्हि का स्थितिः? नाम स्त्रीत्वविवक्षायां गोकक्ष्य य भत्वात् अकारलोपः, गोकक्ष्य य। ततः अत्र विद्यमानः यः यकारः तस्य लोपः वक्तव्यः हलस्तद्धितस्य इत्यनेन, नाम मध्ये यः यकारः। अतः गोकक्ष्य, गोकक्ष्य ञङन्तं लभ्यते, ञङन्तात् ञश्चापि इत्यनेन चापि सति गोकक्ष्या इति रूपं सिद्ध्यति इत्यर्थः। सम्यक्। एवं रीत्या अत्र सङ्गतिः विधेया। इति कानिचन उदाहरणानि उक्तवान्। इतः अग्रे अत्र एकं गणसूत्रं वर्तते। तच्च गणसूत्रम् इत्थं किं? भोजक्षत्रिये नैव, ततः अपि पूर्वं वर्तते सूतयुवत्याम् इति कथयति गणसूत्रमिदं। तस्य अर्थं कथयति। सूतशब्दः युवत्यां श्यङ् लभते इत्यर्थः। सूत इति अविभक्तिकः निर्देशः गणपाठे कृतः वर्तते इति चिन्तनीयं। नाम युवत्यार्थे एवं खलु, सूत्या नाम सूतस्य अपत्यं युवतिः इत्यर्थः। इत्यस्मिन् अर्थे अत्र श्यङ् प्रत्ययः भवति। अतः सूत य भत्वात् अकारलोपः, सूत् य सूत्या, यङश्चापित्यनेन चापि सति सूत्या इति रूपं भवति। कः अर्थः? प्राप्तयौवना इत्यर्थः। नाम सूतस्य सा पुत्री या यौवनावस्थां प्राप्तवती अस्ति इत्यर्थः। अग्रे कथयति जातौ तु सूती इत्येव, नाम जातौ सत्यां तु जातेरस्त्रीविषयादयो पदात् इत्यनेन साक्षात् सूतशब्दात् ङीषि सति सूती इत्येव उदाहरणं तत्र मन्तव्यम् इत्यर्थः।
एवं खलु। तत्र अपत्यार्थः नास्ति, जात्यर्थः वर्तते। सूतजातौ उत्पन्ना काचित् स्त्री सूती इत्यर्थः। इति एकं वार्तिकं। द्वितीयं वार्तिकं भोजक्षत्रिये। तत्र उच्यते इदमपि गणसूत्रं। कः अर्थः? नाम भोजसम्बन्धी यदि काचित् क्षत्रिया युवतिः विवक्षिता भवति तदा भोजशब्दादपि ष्यङ् प्रत्ययः भवति। तर्हि तत्र कथं विग्रहः? भोजानाम् अपत्यं युवतिः, नाम भोजानाम् अपत्यं युवति। देशार्थः तु अत्र न गम्यते। नाम भोजाः ये सन्ति क्षत्रियाः, तेषां या तेषु कस्यचित् क्षत्रियस्य युवतिः अपत्यं नाम पुत्री काचित् वर्तते, सा विवक्षणीया यदि, तर्हि भोजशब्दात् तत्र ष्यङ् प्रत्ययः वक्तव्यः। गणसूत्रसामर्थ्यात् तत्र भोज ष्यङ्, भोज य, अकारलोपः, भोज य। आदिवृद्ध्यर्थं निमित्तं किमपि नास्ति, अतः आदिवृद्धिः न भवति। यतः ष्यङ् न तु इङित् अस्ति, न च णित् अस्ति, न च कित् वर्तते। अतः भोज्य ञश्चाप् इत्यनेन चाप् भोज्या इति रूपं सिद्धं भवति इत्यर्थः। सम्यक्। एवमेव अन्येपि शब्दाः क्रौड्यादिगणे ये सन्ति ते द्रष्टव्याः, तत्तदनुसारं रूपसिद्धिः अस्माभिः अनुष्ठेया इत्यर्थः। सम्यक्। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। तदधुना मित्राणि अपत्याधिकारप्रकरणस्य अन्तिमं सूत्रं वयं पठन्तः स्मः। सूत्रम् एवं भवति। तत्र दैवयज्ञे शौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्योऽन्यतरस्याम्। अत्र पाठः वर्तते काण्डे, काण्ठे नास्ति। दैवयज्ञे शौचिवृक्षिसात्यमुग्रिकाण्डे विद्धिभ्योऽन्यतरस्याम्। अस्य पाठभेदविषये अपि अग्रे अन्ते चर्चयिष्यते व्याख्यात्र। भवतु नाम पदच्छेदं पश्यामः। दैवयज्ञे शौचिवृक्षिसात्यमुग्रिकाण्ठे विद्धिभ्यः इति एकं पदं वर्तते, पञ्चमी विभक्तिः वर्तते, बहुवचनं च अत्र अस्ति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं वर्तते। तत्र विग्रहः द्रष्टव्यः। तत्र दैवयज्ञिश्च शौचिवृक्षिश्च सात्यमुग्रिश्च काण्ठे विद्धिश्च। दैवयज्ञि शौचिवृक्षि सात्यमुग्रि काण्डे विद्धयः तेभ्यः। दैवयज्ञि शौचिवृक्षि सात्यमुग्रि काण्डे विद्धिभ्यः। एवं रीत्या पञ्चम्यन्तम् अत्र भवति। अत्र च तत्र इतरेतरयोगद्वन्द्वः भवति, इतरेतरयोगद्वन्द्वसमासः अत्र भवति। तद्धिताः ष्यङ् अनुपसर्जनात् स्त्रियां प्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। एवं किल। अनुपसर्जनात् इत्यस्य अनुवर्तनं तत्र पूर्वम् अस्माभिः, नाम सः अधिकारः अपि अस्माभिः पठितः अस्त्येव। भवतु। तत्र अग्रे कथयति। व्याख्यात्रा किमुच्यते तद् द्रष्टव्यम्। अगोत्रार्थमिति। तत्र मूले सूत्रार्थः उच्यते। एभ्यः चतुर्भ्यः ष्यङ् वा, नाम विकल्पेन ष्यङ् भवति इत्यर्थः। एभ्यः चतुर्भ्यः, केभ्यः चतुर्भ्यः? अत्र ये चत्वारः पठिताः के दैवयज्ञि इति एकः शब्दः, शौचिवृक्षि इति अपरः शब्दः, सात्यमुग्रि इति अपरः तृतीयः शब्दः, काण्डे विद्धि इति चतुर्थः शब्दः। एतेभ्यः ष्यङ् प्रत्ययः विकल्पेन भवति इत्यर्थः। स्त्रियां। सम्यक्। अगोत्रार्थमिति कथयति। अनन्तरापत्यार्थमित्यर्थः।
भाष्यस्वारस्यात् अत्र अणियोरनार्षयोर् गुरुगोत्तमयोः ष्यङ्गोत्रे इत्यत्र गोत्रं नाम पारिभाषिकमेव अपत्यं पौत्रवृदिगोत्रम्। अतः प्रकृते अगोत्रार्थम् इत्युच्यते, नाम अनन्तरं विद्यमानं यदपत्यं तदर्थम् इति एतत् अत्र कथ्यते। एवं खलु? अतः तत्र अयं विषयः स्फुटीक्रियते। नाम तत्र पूर्वं भाष्यस्य सिद्धान्तः खलु पठितः अस्माभिः गतपाठे, किं गोत्रावयुतं मिश्रितम् अनन्तरापत्यं तदर्थमिति भाष्ये स्पष्टम्। एवञ्च पूर्वसूत्रे पत्याधिकार बहिर्भूते पारिभाषिकमेव गोत्रं गृह्यते इति भाष्यस्वरसः। ओहो हा, गतसूत्रे किञ्चित् परिष्कारः अपेक्षितः भोः, अवधानं कुर्वन्तु, तदधुना स्फुटं जातम्। गतसूत्रे तु अनन्तरापत्यार्थे एव वर्तते प्रत्ययः, परन्तु कीदृशे अनन्तरापत्यार्थे? गोत्रावयुतम् अर्थात् गोत्रं मिश्रितम् अनन्तरापत्यं तदर्थं। ततः प्राक्तनसूत्रे तु पारिभाषिकं गोत्रं गृह्यते, गतसूत्रे तथा नासीत्। एवं खलु? अत एव अत्र किमुक्तम्? अगोत्रार्थम् अर्थात् अनन्तरापत्यार्थम्। अनन्तरापत्यञ्च यद्वर्तते तन्न अपत्यं तत्र अपत्यं पौत्रवृद्धिगोत्रम् इति नान्तर्भवति इति बुद्धौ स्थापनीयं। भवतु, अधुना विषयः स्पष्टः जातः, परन्तु अवधानं कुर्वन्तु। सम्यक्। अतः अगोत्रार्थम् इत्युच्यते, नाम गोत्रसंज्ञा यस्य नास्ति तादृश अपत्यार्थमिदम् इत्यर्थः। कथयति? प्रवर्तते इति मूले उक्तम्। अगोत्रार्थमिदं गोत्रेऽपि परत्वात् प्रवर्तते। ओहो, तथापि अस्ति वा? पश्यामः। किं विकल्प इति शेषः? नाम इदम् अगोत्रार्थं गोत्रे अपि, नाम गोत्रार्थे अपि परत्वात् प्रवर्तते इत्यर्थः। कथम् अर्थद्वयम् अत्र स्वीकृतम्? कथयति, तत्त्वबोधिनीकारः अपि कथयति। नाम तथा च उभयत्र विभाषा इति भावः इति कथयति। अत्रावधेयं तत् पश्यन्तु। नाम किम् अवधेयम्? अणयोः इति सूत्रे इति शास्त्रीयं गोत्रं गृह्यते यदि शास्त्रीयं गोत्रं गृह्यते तदा अगोत्रार्थमिदमिति इत्यादिग्रन्थः स्वरसतः सङ्गच्छते इति। नाम तत्र शास्त्रीयं गोत्रं गृह्यते इति। यदि तु लौकिकं गोत्रमेव तत्र गृह्यते तदा अणयोः इति नित्यप्राप्ते विकल्पार्थम् इदम् इत्येव व्याख्यातुम् उचितम् इति। परन्तु अत्र मूले किं कथयन्नस्ति ग्रन्थकारः? नाम अगोत्रार्थम् इदं गोत्रे अपि, नाम अगोत्रार्थम् इदं सूत्रं, परन्तु गोत्रे अपि, नाम गोत्रे इत्यस्यापि अनुवर्तनं भवति। अतः गोत्रे अपि परत्वात् प्रवर्तते। नाम परत्वात्, कस्मात् परत्वात्? अणियोरनार्षयोः इति वा इति कथयन्नस्ति। कथम् अस्य वाक्यस्य सङ्गतिः इति तत्र चिन्तनं कर्तव्यं। तत्र सङ्गतिः एवं कर्तव्या। पश्यन्तु, एतेन अन्यतरस्याम् इत्युक्तं खलु, विकल्पेन। नाम पक्षे नाम एकस्मिन् पक्षे अगोत्रार्थम् अत्र प्रत्ययः भवति, एवं खलु? यत्र न भवति तत्र प्रत्ययः कः विशिष्टः? इयं खलु? इय इति च गोत्रे अपि, नाम तत्र गोत्रेऽपि तत्र प्रवृत्तिः भवत्येव। नाम अत इय इति सूत्रं परतः पठितं खलु। अतः विकल्पे सति प्रकृते, नाम विकल्पस्य अपरस्मिन् पक्षे अत्र परत्वात् इय प्रत्ययस्यापि प्रवृत्तिः भवत्येव, नाम इय अत्र तिष्ठत्येव इति। नाम तत्र किं कथयति? तत्र व्याख्याता विकल्पः इति शेषः, एवं खलु? तत्र एतेन तत्त्वबोधिनीकारेण तु उक्तमेव, नाम उभयत्र विभाषा अस्ति एषा। प्राप्ते विकल्पः क्रियते, अप्राप्ते अपि विकल्पः क्रियते इत्यर्थः। तेन किं? तेन नाम अनन्तरापत्यार्थे अपि एतेन प्रत्ययः भवति, अपि च गोत्रापत्यार्थे अपि एतेन प्रत्ययः भवति इति अत्र
विषयः अस्माभिः भवति बुद्धौ स्थापनीयः। एवं किल। अतः अयम् अभिप्रायः अस्य वचनस्य ग्राह्यः। नाम सूत्रम् इदं यद्यपि अगोत्रार्थमेव वर्तते, परन्तु गोत्रेपि एतत् सूत्रं वस्तुतः परत्वं तु अस्य एव। कस्य पूर्वं यद् विधानम् अस्माभिः श्रुतं दृष्टं च किम् अणियोरनार्षयोः इति ष्यङ् इत्यादि, तत्तु गोत्रे एव अस्ति इत्युक्तं खलु। परन्तु एतेन अगोत्रार्थम् अस्य विधानं कृतं, परन्तु विकल्पारम्भसामर्थ्यात् गोत्रेपि अस्य प्रवृत्तिः परत्वात् भवति। नाम अणियोः इत्यपेक्षया एतत् सूत्रं परत्वं भजते, अत्र च विकल्पः वर्तते। अतः अगोत्रार्थमपि गोत्रार्थमपि अत्र प्रत्ययः उभयथापि भवति इत्यर्थः इति समन्वयनम् अत्र कर्तव्यम्। अयमेव च विशेषः। सम्यक् कथयति। पक्षे इतो मनुष्य इति ङीष् ङीष् प्रत्ययः भवति। अतः रूपद्वयं लप्स्यते। किं दैवयज्ञ दैवयज्ञी इत्यादि। तर्हि प्रथमः शब्दः कः? दैवयज्ञी। कथं विग्रहः? तत्र देवयज्ञस्य अपत्यम् इत्यस्मिन् अर्थे अत इञ इत्यनेन आदौ इञ प्रत्ययः कर्तव्यः। दैवयज्ञी इति शब्दः साधनीयः। एवं खलु। तत्र नाम एतेन सूत्रेण ष्यङ् प्रत्ययः दैवयज्ञीय अकारस्य लोपः भवति खलु। ईकारस्य दैवयज्ञी इत्यत्र विद्यमानः यः ईकारः तस्य लोपः दैवयज्ञीय। ततः किमवशिष्यते? नाम ईकारलोपानन्तरं किमवशिष्यते? दैवयज्ञ दैवयज्ञ नाम ज्ञ इत्यपि भवति, य इत्यपि आगच्छति। दैवयज्ञ इति लभ्यते। ततः यङश्चाप् इत्यनेन चाप् प्रत्ययः भवति। दैवयज्ञ इति भवति। एवं खलु। अतः ष्यङः पक्षे दैवयज्ञ इति उदाहरणं भवति। यत्र न तत्र पक्षे इतो मनुष्यजातेः इत्यनेन ङीष् एव भवति। कुतः? कस्मात्? दैवयज्ञी इति इदन्तात् इतो मनुष्यजातेः इत्यनेन सूत्रेण ङीष् प्रत्ययः भवति। अतः दैवयज्ञी दैवयज्ञी इति उदाहरणं पक्षे भवति इत्यर्थः। एवम् अन्यानि अपि उदाहरणानि तत्र ज्ञातव्यानि। यथा शौचीवृक्ष्या। तत्र शौचिवृक्षि इति शब्दः मूले भवति, तस्मात् ष्यङि सति शौचिवृक्ष् या शौचिवृक्ष्य। ततः चाप् शौचिवृक्ष्या सुप्रत्ययः लुक् शौचिवृक्ष्या इति उदाहरणं सिद्ध्यति। पक्षे शौचिवृक्षि इत्यस्मात् शब्दात् इति शब्दः इकारान्तः इति कृत्वा इकारान्तात् अस्मात् शब्दात् तत्र ङीष् प्रत्ययः भवति। शौचिवृक्षी इति सिद्ध्यति इति द्वितीयः शब्दः। तृतीयः शब्दः कः? सात्यमुग्री। सात्यमुग्री शब्दादपि ष्यङ् प्रत्ययः। सम्यक्। अतः सात्यमुग्री य इकारलोपः। सात्यमुग्र्य सात्यमुग्र्य यङन्तात् चाप् यङश्चाप् इत्यनेन सात्यमुग्र्या। एवं खलु। पक्षे तु तत्र सात्यमुग्री इत्येव शब्दः भवति, ततः इदन्तत्वात् ङीष् भवति। सात्यमुग्री इति रूपं सिद्ध्यति इत्यर्थः। एवं किल। ततः अग्रे अन्तिमः शब्दः भवति काण्डे विद्धि। तस्मात् ष्यङि सति काण्डे विद्ध्या चाप् काण्डे विद्ध्या। ततः तत्र सुपः लुकि सति काण्डे विद्ध्या इति सिद्ध्यति। यत्र न तत्र तु इतो मनुष्यजाते इत्यनेन ङीषि सति काण्डे विद्धि इति सिद्ध्यति। तदेतत् सर्वं व्याख्याता अपि कथयन्नस्ति। पश्यन्तु। दैवयज्ञीति नाम देवयज्ञस्य अपत्यं स्त्री इति विग्रहे अत इञन्तात् ष्यङ् विकल्पः रूपसिद्धिः कृता अस्माभिः। अग्रे कथयति इत्यादि। अग्रे कथयति इत्यादि नाम अन्ये त्रयः अपि। यद्यपि साधितानि उदाहरणानि तथापि व्याख्यापूर्वकम् उपसंहरणं कुर्मः।
शुचिवृक्षस्य अपत्यं तत्र इदं प्रातिपदिकं स्वीकर्तव्यं शुचिवृक्षस्य अपत्यं स्त्री शौचिवृक्ष्या नाम श्यङ् प्रत्यये पक्षे एवं खलु तत्र शुचिवृक्षशब्दादातु इञ प्रत्ययः इञन्तात् तर्हि तत्र शौचिवृक्षि इति सिद्ध्यति तस्मात् श्यङ् पक्षे इञन्तात् ङीष् इत्यर्थः अग्रे सत्यमुग्रः कथयति निपातनात् मुम् नाम सत्याय उग्रः अथवा सत्येन उग्रः इति किमपि स्यात् तत्र मध्ये मुमागमः भवति निपातनवशादेव यः म मध्ये श्रूयते इत्यर्थः अतः सत्यमुग्रशब्दात् तत्र इयं प्रत्ययः सात्यमुग्रि इति सिद्ध्यति तस्मात् इयन्तात् तत्र श्यङि सति सात्यमुग्र्य इति सिद्ध्यति तस्मात् चापि सति सात्यमुग्र्या इति सिद्ध्यति पक्षे इतो मनुष्यजातेः इत्यनेन इयन्तात् श्यङ् भवति इत्यर्थः क्षन्तव्यः इयन्तात् तत्र ङीष् भवति इत्यर्थः अतः सात्यमुग्री इति सिद्ध्यति अग्रे काण्डेन विद्धः काण्डे विद्धः तत्र कथयति निपातनात् एदत्वं निपातनात् एत्वम् अर्थात् एकारः तत्र निपातनवशात् नाम सूत्रे निपातनवशात् एकारः तत्र अस्ति मध्ये काण्डे विद्धः कथयति काण्डे विद्धस्य अपत्यं स्त्री काण्डे विद्ध्या नाम श्यङः पक्षे इदम् उदाहरणं काण्डे विद्धस्य अपत्यम् इत्यस्मिन् अर्थे अदन्तत्वात् तत्र इञ इति भवति काण्डे विद्धि इति तस्मात् श्यङ् इकारलोपे सति काण्डे विद्ध्या इति रूपं सिद्ध्यति चापि च सति नाम चाप् इत्यपि प्रत्ययः तत्र भवति इत्यर्थः पक्षे तु तदेव नाम इदन्तत्वात् ङीष् भवति इतो मनुष्यजातेः अतः काण्डे विद्धि इति सिद्ध्यति पाठान्तरं कथयति काण्ठे विद्धीति पाठान्तरं नाम एवमत्र पाठान्तरमपि दृश्यते कथं कण्ठे विद्धं वेदः यस्य सः कण्ठे विद्धः तस्यापत्यं काण्ठे विद्धिः स्त्रीत्वविवक्षायां काण्ठे विद्ध्या नाम काण्ठे विद्धस्य अपत्यं स्त्री काण्ठे विद्ध्या श्यङ् प्रत्ययद्वारा पक्षे ईकारः भवति नाम ङीष् प्रत्ययः भवति इतो मनुष्यजातेः इत्यनेन इति कृत्वा काण्ठे विद्धि इत्यपि रूपं भवति इत्यर्थः सम्यक् इत्यपत्याधिकारप्रकरणम् व्याख्यात्रापि इदमेव उक्तम् इत्यपत्याधिकारप्रकरणम् एवञ्च मित्राणि अपत्याधिकारप्रकरणस्य अन्तिमः अयं पाठः अपि 46 पाठः सम्पन्नतां गतः समग्रः अपि अपत्याधिकारव्यवस्थायाः विषयः अस्माभिः अत्र चर्चितः महान् कश्चन अधिकारः एषः प्रवृत्तः इदानीम् एतं समग्रमपि विषयं वयं बुद्धौ संस्थाप्य अथवा तत्तत्समये अपेक्षितं विषयं पुस्तके दृष्ट्वा निर्णेतुं शक्नुमः यत् तद् अपत्यस्य अर्थे अस्माभिः कीदृशाः विशिष्टाः तद्धितप्रत्यययुक्ताः प्रयोगाः कर्तुं शक्यन्ते इति अचिरेण एव अस्माकं नाम अग्रिमपाठादारभ्य अग्रिमप्रकरणस्य आरम्भः भविष्यति वयम् अग्रिमं प्रकरणं पठिष्यामः तत्र अग्रिमे प्रकरणे यः विशेषः सः तत्रैव द्रक्ष्यते अद्यतनपाठस्य अस्य अपत्याधिकारप्रकरणस्य च अत्रैव सम्पन्नता क्रियते मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते नमः सर्वेभ्यः श्रोतृभ्यः एवञ्च 46 पाठः अस्य प्रकरणस्य समाप्तिं गतः अन्तिमश्च अयं पाठः सम्पन्नः।